सर्वे सर्वे
latinos, miserables, we be out of water. It is a state of the Caribbean, but in a lot of Tama, but to Paraspar and Preacher, Mr. Yakana Radipa, the book of Payasa, the Mitchell, the Hitchipami, the Tapu Janani Nata, Pam Hanto Parikanchade. Just to come.
पथेरा ज्ञान गमिष्यामि पिता किला आमुखानं नरेशानं चिन्त्यन्त्यन्तयोगिता सर्वशास्त्रेषु संस्थातो वैरं वचनं किला एकमेव मनोनार्यं निरीक्ष्यस्यान्न चापरा सतीत्वं निर्गतं तस्य व्याख्याते बहुनना संकल्पयन्ति ते सर्वे दृष्टा मे भवता त्वति कामुकम् तथाहं मण्डपे गत्वा वयमेवास्त्रियाकृतं वृद्धेरिति कृतं वयं न करिष्यामि साङ्गतं पत्नीकृतं तथा कामं करिष्येऽहं सुकृता सामान्यपदमं गत्वा कृत्वा सङ्कल्पितं बहु वृणोति चेकं तत्त्वै वृणोमि कथमद्य वै सुदर्शनो मया पूर्वम् स्कन्धे स्वपितरं प्रति शशिकलावाक्यं नाम विंशोऽध्यायः सम्पूर्ण